లడ్డూ ప్రసాదాన్ని సమర్పించిన వారు శ్రవణ్ కుమారు శ్రవణ్ గారు మహేశ్వరి దంపతులు ఐదు కేజీల లడ్డూ ప్రసాదం సమర్పించిన వారు రంగారెడ్డి చంద్రకళ దంపతులు మూడు కిలోల లడ్డూ ప్రసాదాన్ని సంప అమ్మమ్మ విఘ్నేశ్వర స్వామి సమకూర్చిన వారు గోపాలకృష్ణ గీతాంజలి దంపతులు తానూర్జా

शुक्रमसी ज्योतिरस तेजोसी दिवो वसितिद्रेन पवित्रेन वसूभ आज स्पयाम मधुवाता मधुक्ष सिंधव मापीन सतोषदी मधु नमुतोष मधुमन पात गुंडज मधुना स्नपया साधुपहवस्व दिव्याय जन्मने साधु मित्रा वर्णय वायस्पताये मधुमाघा शर्कया स्नृपयामी हलो दोस्त कस्ना आनंद हरि हियोम तत्क्षण योर आवरुण ही हैं गातुम यज्ञ आया गातुम यज्ञ पता तो है यज्ञ आया गातुम यज्ञ उमास समुच्चय विनाश कार्य हम नमः इविक्रेश शरापाद गजानन भगवान की क्या ध्यानम ज्ञानम

ॐ शान्ति शान्तिः शान्तिः सहस्रशीर्षा पुरुषः सहस्राक्षपातुम् विश्वतोरुत्वा अत्यतिष्ठद्दशाङ्गुलम् पुरुषेमेदम् सर्वम् यद्भूतम् यच्च भव्यमुताम् इशानः इदम् नेनातिरोहति यदन्नेनातिरोहति एतावानस्य महिमा नतो ज्याया कुष्टपूरुषः पादोऽस्य विश्वाभूतानि विपाद संतंदवी विपाद उद्दौ देय पुरुषः पादोस्य हवः पुनः ततो विश्वंगविक्रामतो शासनानाश्नेय अभि तस्मा विरण जायता विराजोदि पुरुषः सजातो अतिरचदा पश्चात भूमतोपुरः तत्पुरषेण विशा देव

सहस्रशीर्षा पुरुषः सहस्राक्षसहस्रपातु स्वभूमिश्रोरुता अत्यधिष्ठद्दशाङ्गुलं वृषेमेभूतं यच्च भव्यमुतां तु तत्त्वस्य ईशानः इदन्नेनातिरोहति एतावा नस्य महिमा अतो जायाकृष्टपूरुषः पादोऽस्विश्वाभूतानि

यत्पुरुषेण विशाः देवायवतन्मता वसन्तो स्यासीदार्ज्यम् श्रीष्वद्वश्च सप्ताः स्यात् सम्परिदयः श्रीसप्तकृताः देवायद्यन्तन् माना उमाश्रम् शोकविनाशकार्यम् नमामि विघ्नेश्वर पादपङ्कजम् गजानन भगवान् ध्यायामि ध्यानम् सम्मर्पयामि

सहस्रशीर्षा पुरुषः सहस्राक्षसहस्रपातु स्वभूमिश्वतोरुत्वा अत्यधिष्ठद्दशाङ्गुलम् पुरुषेमेदं सर्वं यद्भूतं यच्च भव्यमुताम्त्वस्य ईशानः इदं मेनातिरोहति एतावा नस्य महिमा अतो जाया कुष्टपूरुषः पादोऽस्य विश्वा त्रिपादस्यां तन्दिवी त्रिपादवूर्धो दैपुरुषः पादवोऽ पुनः ततो विषङ्गक्रामतो शासनानशने अपि तस्माद् विराडजायता विराजवादिपुरुषः स जातोऽतिरिच्यता पश्चात् अशा, भूमिमतो पुनः यत्पुरुषेण विशादेव हे पुरुषे नविशाहा देवाय केवतनमता पसंतो हस्य सीधाजम ऋष्मित्वशरद्दवी सबदा हस्या संपरिदाया चिसत हमिदत्ता ह देवाय तुष्पदे ॐ शान्ति शान्तिः सहस्रशीर्षा पुरुषः सहस्राक्ष सहस्रपातु स्वभूमिम् विश्वतोरुत्वा अत्यतिष्ठद्दशाङ्गुलम् पुरुषे सर्वम् सर्वं यच्च भव्यमुताम् ऋतत्वस्य ईशानः इदम् नेनातिरोहति एतावा महिमा अतो जायाकृष्टपूरुषः पादोऽस्य विश्वा

यत्पुरुषेण विशाः देवा यतन्वता वसन्तोऽस्याज्यम् श्रीष्वद्वश्च लब्दविः सप्ताः स्यात् सम्परिदयः श्रीसप्तकृताः देवा बाला उमाश्रम् शोकविनाशकार्यम् नमामि विघ्नेश्वर पादपङ्कजम् गजानन भगवान् की ध्यायामि ध्यानम् सम्मर्पयामि हयाम सिंध समर्पया めちゃくちゃ楽しみ。